student scholars in association with Goa Headmasters Association. नमो नमः प्रिय छात्राः, भवतां सर्वेषाम् अस्मिन् संस्कृतवर्गे हार्दं स्वागतम्। तर्हि छात्राः, भवन्तः सर्वे जानन्ति वा यत् अस्मिन् जगति कति देशाः सन्ति? अस्मिन् जगति 95% देशाः सन्ति। तर्हि एतेषु 95% देशेषु कश्चन देशः कथं ज्ञातव्यः? भवन्तः जानन्ति वा? अस्तु, अहं वदामि। प्रत्येकं देशस्य ध्वजं दृष्ट्वा एव वयं देशानां नामानि वक्तुं शक्नुमः। देशस्य परिचयः नाम तस्य देशस्य ध्वजः एव अस्ति। ध्वजस्योपरि स्थितं प्रतीकं नाम चिह्नं दृष्ट्वा एव सः देशः ज्ञातव्यः। 1912तमे वर्षे सर्वप्रथमं डेन्मार्क देशेन तथा च अनन्तरं स्विट्ज़र्लेण्ड् देशेन राष्ट्रध्वजस्य परम्परायाः आरम्भः कृतः। अनन्तरं शनैः सर्वैः देशैः तयोः देशयोः अनुकरणं कृतम्। तेषु देशेषु अस्माकं भारतदेशः अपि आसीत्। भारतस्य राष्ट्रीयध्वजे त्रिवर्णाः सन्ति: केशरवर्णः, श्वेतवर्णः तथा च हरितवर्णः। अतः तस्मै तिरङ्गा इति कथ्यते। ध्वजस्य मध्यभागे अशोकचक्रम् अपि अस्ति। अस्माकं भारतदेशः राष्ट्रध्वजं स्वातन्त्र्यात् 24 दिनात् पूर्वमेव, नाम 22 जुलै 1794-तमे वर्षे अङ्गीकृतवान्। तर्हि छात्राः, वयम् इदानीम् अस्माकं राष्ट्रध्वजस्य उपरि आधारितं पाठम् अधुना पठामः। केचन बालकाः काश्चन बालिकाश्च स्वतन्त्रतादिवसस्य ध्वजारोहणसमारोहे सोत्साहं गच्छन्तः परस्परं सल्लपन्ति। अहं पुनः पठामि। केचन बालकाः काश्चन बालिकाश्च स्वतन्त्रतादिवसस्य ध्वजारोहणसमारोहे सोत्साहं गच्छन्तः परस्परं सल्लपन्ति। कस्मिंश्चित् विद्यालये स्वतन्त्रतादिवसस्य ध्वजारोहणसमारोहः अस्ति। ध्वजारोहणसमारोहः कदा भवति? नाम कस्मिन् दिनाङ्के अस्ति? ध्वजारोहणसमारोहः ऑगस्ट मासस्य 15 दिनाङ्के अस्ति। तस्मिन् समारोहे, समारोहः इति शब्दस्य कृते पर्यायपदम् अस्ति कार्यक्रमः। तस्मिन् समारोहे नाम कार्यक्रमे सोत्साहं गच्छन्तः, सोत्साहं नाम उत्साहेन सह वा आनन्देन सह गच्छन्तः नाम जाणारि। केचन बालकाः काश्चन बालिकाश्च। अत्र बालकाः इति शब्दस्य बहुवचनम् अस्ति, यथा बालकः, बालकौ, बालकाः। अतः केचन इति संधियुक्त शब्दे के अधिकचन अत्र के इति किं सर्वनाम्नः प्रथमा विभक्तेः बहुवचनं स्वीकृतं। कः, कौ, के।
केचन बालकाः काश्चन बालिकाश्च। अत्रापि तथैव बालिकाः इति शब्दस्य बहुवचनम् अस्ति, अतः किं सर्वनाम्नः स्त्रीलिङ्गी प्रथमा विभक्तेः बहुवचनं स्वीकृतं। का, के, काः प्रथमा, काश्चन बालिकाश्च। काश्चन इति पदस्य सन्धिविच्छेदं यथा काः अधिक चन, तथा च बालिकाश्च इति शब्दस्य सन्धिविच्छेदं बालिकाः अधिक च। काश्चन बालिकाश्च परस्परं सल्लपन्ति, नाम परस्परं सम्भाषणं कुर्वन्ति, वार्तालापं कुर्वन्ति। तेषु छात्रेषु देवेश नामकः कश्चन बालकः अस्ति। सः सर्वान् छात्रान् वदति, अद्य स्वातन्त्र्यदिनम् अस्ति। अद्य स्वतन्त्रता दिवसः, नाम अद्य नाम आज स्वातन्त्र्यदिनम् अस्ति। अद्यतने दिवसे एव भारतदेशः ब्रिटिश शासनात् स्वातन्त्र्यं प्राप्नोत्। अस्माकं विद्यालयस्य प्राचार्यः ध्वजारोहणं करिष्यति। सः वदति, अस्माकं विद्यालयस्य प्राचार्यः, प्राचार्यः नाम प्रधानाचार्यः, मुख्याध्यापकः, मुख्याध्यापकः ध्वजारोहणं करिष्यति। अनन्तरं छात्राः सांस्कृतिककार्यक्रमान् सादरीकरिष्यन्ति। अनन्तरं छात्राणां सांस्कृतिककार्यक्रमः भविष्यति। भवन्तः सर्वे जानन्ति एव यत् विद्यालये सांस्कृतिककार्यक्रमे बालकाः तथा च बालिकाः किं किं कुर्वन्ति। गीतानि, देशभक्तिगीतानि गायन्ति, अनन्तरं नृत्यानि कुर्वन्ति, तथा च भाषणानि कुर्वन्ति। कार्यक्रमस्य अन्ते मधुरवितरणं भविष्यति। कार्यक्रमस्य अन्ते मधुरवितरणं भविष्यति। मधुर इति शब्दस्य कृते पर्यायपदम् अस्ति मिष्टं खाद्यं। मधुरं नाम मिष्टं खाद्यं। तस्य कार्यक्रमस्य अन्ते वितरणं भविष्यति। अत्र अस्माकम् इति एकः शब्दः अस्ति। तस्य शब्दस्य रूपपरिचयः मया अत्र लिखितः अस्ति। अस्माकं नाम अस्मत् सर्वनाम्नः षष्ठी विभक्तेः बहुवचनम् अस्ति। मम मे आवयोः नौ, अस्माकं नः षष्ठी। तथा च करिष्यति इति क्रियापदम् अस्ति। तस्य रूपपरिचयः यथा क्रूधातुः, तस्य लृट् लकारः प्रथमपुरुषः एकवचनं, करिष्यति, करिष्यतः, करिष्यन्ति। तथा च अन्यमेकं क्रियापदम् अस्ति भविष्यति। तस्य रूपपरिचयः भूभवधातुः, लृट् लकारः प्रथमपुरुषः एकवचनम्। अनन्तरं डेविडः शुचिं पृच्छति। अस्मिन् वाक्ये कानिचन समासपदानि सन्ति, यथा स्वतन्त्रता दिवसः, स्वतन्त्रतायाः दिवसः इति विग्रहः भवति। समासनाम अस्ति षष्ठी तत्पुरुषः।
षष्ठी तत्पुरुषः। द्वितीयः ध्वजारोहणं। ध्वजारोहणं ध्वजस्य आरोहणं ध्वजारोहणं, षष्ठी तत्पुरुषः। अनन्तरं सांस्कृतिककार्यक्रमाः। सांस्कृतिकाः कार्यक्रमाः सांस्कृतिककार्यक्रमाः। समासनाम अस्ति कर्मधारयः। अन्तिमं मधुरवितरणं। मधुरस्य वितरणं मधुरवितरणं, समासनाम अस्ति षष्ठी तत्पुरुषः। अनन्तरं डेविडः। शुचे जानासि त्वम् अस्माकं ध्वजस्य किं नाम? डेविडः शुचिं पृच्छति, हे शुचे, भवती अस्माकं ध्वजस्य नाम किम् अस्ति इति जानाति वा? अत्र जानासि इति क्रियापदम् अस्ति, तस्य रूपपरिचयः ज्ञाधातुः लट् लकारः मध्यमपुरुषः एकवचनं जानासि, त्वं जानासि। शुचिः। अरे कः एतादृशः भारतीयः यः अस्य ध्वजस्य विषये न जानाति? अस्माकं देशस्य ध्वजः त्रिवर्णः इति। शुचिः उत्तरं वदति, अरे एतादृशः कः भारतीयः अस्ति यः अस्माकं त्रिवर्णस्य ध्वजस्य विषये न जानाति? अस्माकं देशस्य ध्वजः त्रिवर्णः अस्ति। नाम अस्माकं देशस्य ध्वजस्य नाम त्रिवर्णः अस्ति इति शुचिः उत्तरं ददाति। अत्र त्रिवर्णः इति एकं सामासिकं पदमस्ति। त्रिवर्णः नाम त्रयः वर्णाः यस्मिन् सः त्रिवर्णः। बहुव्रीहिः, समासस्य नाम अस्ति बहुव्रीहिः। अनन्तरं सलीमः। शुचे अस्य नाम त्रिवर्णः कथम्? सलीमः शुचिं पृच्छति, हे शुचे, अस्य नाम भारतदेशस्य। अस्य इति इदं सर्वनाम्नः पुल्लिङ्गि षष्ठीविभक्तेः एकवचनम् अस्ति। अस्य नाम भारतदेशस्य ध्वजस्य नाम त्रिवर्णः कथम्? वयं भारतीयाः एतस्य नामकरणं त्रिवर्णः इति कथं कृतवन्तः इति सलीमः शुचिं प्रश्नं पृच्छति। अनन्तरं देवेशः। अस्मिन् ध्वजे त्रयः वर्णाः सन्ति, अतः त्रिवर्णः। किं त्वम् एतेषां वर्णानां नामानि जानासि? देवेशः वदति, अस्मिन् नाम भारतदेशस्य ध्वजे त्रयः वर्णाः सन्ति। त्रयः रङ्गाः। वर्ण इति शब्दस्य पर्यायपदम् अस्ति रङ्गः। अस्मिन् नाम भारतदेशस्य ध्वजे त्रयः वर्णाः सन्ति, त्रयः रङ्गाः सन्ति, अतः एतस्य नाम त्रिवर्णः। किं त्वम् एतेषां वर्णानां नामानि जानासि वा? ध्वजे के त्रयः वर्णाः सन्ति, तेषां नामानि जानासि वा इति देवेशः पृच्छति। सलीमः, अरे केशरवर्णः, श्वेतः, हरितः च एते त्रयः वर्णाः। सलीमः देवेशम् उत्तरं वदति, अरे अत्र त्रयः वर्णाः सन्ति। प्रथमः अस्ति केशरवर्णः। केशरवर्णस्य कृते पर्यायपदम् अस्ति काषायवर्णः। द्वितीयः श्वेतवर्णः, तस्य कृते पर्यायपदम् अस्ति धवलः।
श्वेतवर्णः अस्ति नाम धवलः। तृतीयः अस्ति हरितः। हरितः नाम पर्णस्य वर्णः, पानांचा रंग, पर्णस्य वर्णः नाम केशरवर्णः, श्वेतवर्णः, हरितवर्णः। एते त्रयः वर्णाः अत्र नाम ध्वजे सन्ति। देवेशः पृच्छति अस्माकं ध्वजे एते त्रयः एव वर्णाः कथं गृहीताः। देवेशः पृच्छति अस्माकं ध्वजे नाम अस्माकं त्रिवर्णे ध्वजे, सर्वेषां भारतीयानां ध्वजे एते त्रयः एव वर्णाः कथं गृहीताः नाम किमर्थं गृहीताः। वर्णाः तु बहवः सन्ति, तेषु एते त्रयः एव वर्णाः किमर्थं गृहीताः, तस्य किमपि कारणम् अस्ति वा इति देवेशः पृच्छति। सलीमः एतेषां त्रयाणां वर्णानाम् अत्र विशेषः अभिप्रायः। सलीमः वदति अत्र नाम त्रिवर्णे ध्वजे स्वीकृतानां त्रयाणां वर्णानां नाम रङ्गानां विशेषः अभिप्रायः अस्ति। नाम विशेषं किमपि कारणम् अस्ति। अभिप्रायः नाम कारणं, विशेषं किमपि कारणम् अस्ति, अतः एते त्रयः वर्णाः स्वीकृताः। अनन्तरं देवेशः पृच्छति कः विशेषः। देवेशः पृच्छति सः विशेषः कः अस्ति। सलीमः शृणु केशरवर्णः शौर्यस्य, श्वेतः शान्तेः, हरितः च समृद्धेः सूचकः अस्ति। स्वयं च अयं ध्वजः अनेकत्वे एकत्वस्य द्योतकः। सलीमः वदति शृणु केशरवर्णः शौर्यस्य प्रतीकः अस्ति, श्वेतः वर्णः शान्तेः सूचकः अस्ति, हरितः वर्णः समृद्धेः सूचकः अस्ति। अस्मिन् ध्वजे त्रयः वर्णाः सन्ति, किन्तु ध्वजः एकः एव अस्ति। वर्णाः त्रयः, ध्वजः एकः, नाम स्वयं अयं ध्वजः अनेकत्वे अपि एकत्वस्य द्योतकः अस्ति। नाम एकतां प्रकटयति, एकत्वं द्योतयति इति सलीमः वदति। अत्र अस्मिन् वाक्ये हरितश्च इति सन्धियुक्तशब्दः अस्ति, तस्य विच्छेदम् अत्र कृतमस्ति, हरितः अधिक च। अनन्तरं शुचिः पृच्छति किम् एतासां पट्टिकानाम् अन्यद् अपि महत्त्वम्। शुचिः पृच्छति ध्वजे तिस्रः पट्टिकाः सन्ति, एतासां पट्टिकानाम् अन्यत् किमपि महत्त्वम् अस्ति वा इति शुचिः पृच्छति। अत्र अन्यदपि इति सन्धियुक्त शब्दः अस्ति, तस्य विच्छेदः अन्यद् अधिक अपि, अन्यद् अधिक अपि। डेविडः आम् ध्वजस्य उपरि स्थिता केशरपट्टिका अग्निशिखा इव ऊर्जस्वितायाः उत्साहस्य च सूचिका। मध्ये स्थिता श्वेतपट्टिका सात्विकतायाः निर्मलतायाः च द्योतिका। अधः स्थिता हरितपट्टिका समृद्धेः प्रगतेश्च संकेतिका। डेविडः वदति आम् एतासां पट्टिकानाम् अन्यदपि महत्त्वमस्ति। शृणु ध्वजस्य उपरि स्थिता या केशरपट्टिका अस्ति, ध्वजस्य उपरि स्थिता या केशरपट्टिका अस्ति सा ऊर्जस्वितायाः नाम तेजस्वितायाः उत्साहस्य च
नाम आनन्दस्य सूचिका अस्ति। मध्ये या श्वेतपट्टिका अस्ति सा सात्विकतां निर्मलतां नाम स्वच्छतां द्योतयन्ति, स्वच्छतां द्योतयन्ती अस्ति। ध्वजस्य अधोभागे स्थिता नाम अधः स्थिता या हरितपट्टिका अस्ति सा समृद्धेः प्रगतेः च संकेतं करोति, नाम अस्माकं सर्वेषां समृद्धिः भवतु प्रगतिः भवतु इति हरितपट्टिका कथयति। अत्र प्रगतेश्च इति सन्धियुक्तशब्दः अस्ति, तस्य विच्छेदः प्रगतेः अधिक च। तथा च अग्निशिखा इति सामासिकपदम् अस्ति, तस्य विग्रहः अग्नेः शिखा षष्ठी तत्पुरुषः इति समासनाम। अनन्तरं तेजिन्दरः शुचे ध्वजस्य मध्ये स्थितस्य चक्रस्य किमपि महत्त्वम् अस्ति किम्? तेजिन्दरः शुचिं पृच्छति, हे शुचे, अस्माकं त्रिवर्णे ध्वजे मध्ये एकं चक्रम् अस्ति, तस्य चक्रस्य किमपि महत्त्वम् अस्ति वा? तच्चक्रं महत्त्वपूर्णम् अस्ति वा इति तेजिन्दरः शुचिं पृच्छति। किमपि इति सन्धियुक्तशब्दः अस्ति, तस्य विच्छेदः किम् अधिक अपि। शुचिः अथ किम्? इदम् अशोकचक्रं सत्यस्य धर्मस्य अहिंसायाश्च द्योतकम्। शुचिः वदति, अथ किम्? आम्, इदम् अशोकचक्रम् अस्ति। इदम् अशोकचक्रं सत्यस्य धर्मस्य अहिंसायाः च द्योतकम्, नाम इदम् अशोकचक्रं सत्यपालनविषये धर्माचरणविषये तथा च अहिंसाविषये अस्मान् बोधयति इति शुचिः वदति। अत्र अहिंसायाश्च तस्य विच्छेदः अहिंसायाः अधिक च। अनन्तरं प्रणवः वदति, किं न जानासि स्वतन्त्रतायाः आन्दोलने अस्य ध्वजस्य महती भूमिका आसीत्? प्रणवः वदति, किं त्वं न जानासि वा? यदा स्वतन्त्रतायाः आन्दोलनं प्रवृत्तं तदा एतस्य ध्वजस्य अतीव महत्त्वपूर्णा भूमिका आसीत्। सर्वे भारतीयाः एनं ध्वजम् अग्रे कृत्य स्वतन्त्रतायाः आन्दोलनं कृतवन्तः। एषा एव सा महत्त्वपूर्णा भूमिका इति प्रणवः वदति। शुचिः का सा ध्वजस्य भूमिका? शुचिः पृच्छति, स्वतन्त्रता आन्दोलने ध्वजस्य महती भूमिका आसीत्, किन्तु सा भूमिका का इति शुचिः पृच्छति। देवेशः, एनं ध्वजम् आश्रित्य एव स्वतन्त्रतायाः आन्दोलनम् अभवत्। देवेशः वदति, एनं नाम त्रिवर्णं ध्वजम् आश्रित्य नाम एनं ध्वजं स्वीकृत्य नाम अग्रे कृत्य एव भारतीय स्वातन्त्र्य आन्दोलनम् अभवत्। ध्वजः स्वातन्त्र्यसैनिकानां कृते प्रेरकः स्फूर्तिदायकः च आसीत्। डेविडः वदति, देशस्य स्वतन्त्रतायै लक्ष्मीबाई, महात्मा गान्धी, जवाहरलाल नेहरू, सुभाषचंद्र बोस, आज़ाद चंद्रशेखर, भगत सिंह, सरोजिनी नायडू, अरुणा असफ अली इत्यादयः
आजीवनं संघर्षम् अकुर्वन् लक्षाधिकाः च जनाः स्वान् प्राणान् अपि अत्यजन्। डेविडः वदति, देशस्य स्वातन्त्र्यनिमित्तं नाम देशः स्वतन्त्रः भवतु इति राणी लक्ष्मीबाई, अनन्तरं महात्मा गान्धी, जवाहरलाल नेहरू, सुभाषचंद्र बोस, आज़ाद चंद्रशेखर, भगत सिंह, सरोजिनी नायडू, अरुणा असफ अली इत्यादयः स्वातन्त्र्यसैनिकाः नाम नेतारः, स्वातन्त्र्यसैनिकाः नाम नेतारः आजीवनं संघर्षं कृतवन्तः। आजीवनं नाम जीवनभर संघर्षं कृतवन्तः नाम ब्रिटिश जनैः सह युद्धं कृतवन्तः। लक्षाधिकाः च जनाः भारतीय स्वातन्त्र्य आन्दोलने स्वान् प्राणान् अपि त्यक्तवन्तः इति डेविडः वदति। अत्र इत्यादयः इति एकं सन्धियुक्तपदम् अस्ति, तस्य विच्छेदः इति अधिक आदयः। प्रश्नपत्रिकायाम् अङ्कद्वयस्य कृते सन्धिं कुरुत वा सन्धिं विघटयत इति प्रश्नम् आगच्छति। अतः भवन्तः यदा पाठं पठन्ति तदा सन्धिविच्छेदं कृत्वा एव पाठः पठन्तु, तेन लाभः भविष्यति। तथा च आजीवनं तथा च लक्षाधिकाः सामासिकपदे स्तः। आजीवनं नाम जीवनं पर्यन्तम् अव्ययीभाव समासः अस्ति। अनन्तरं लक्षाधिकाः, लक्षात् अधिकाः, लक्षाधिकाः पंचमी तत्पुरुषः, समासनाम पंचमी तत्पुरुषः। तेजिन्दरः वदति, अस्माकं त्रिवर्णः ध्वजः स्वाभिमानस्य प्रतीकः, सर्वैः अपि भारतीयैः अस्य सम्मानः करणीयः। अतः अस्माकं सङ्कल्पः स्यात् यत् अस्य राष्ट्रध्वजस्य सम्मानरक्षार्थं वयं सर्वे स्वस्वकर्तव्ये तत्पराः भवेम। अन्ते तेजिन्दरः वदति, अस्माकं त्रिवर्णः ध्वजः स्वाभिमानस्य प्रतीकः अस्ति। प्रतीकः नाम चिह्नं। सर्वे अपि वयं भारतीयाः एतस्य राष्ट्रध्वजस्य सम्मानं कुर्मः। एतस्य सम्मानकरणम् एव अस्माकं कार्यम् अस्ति। अस्माभिः त्रिवर्णस्य ध्वजस्य सम्मानः करणीयः। अतः अस्माकं सङ्कल्पः स्यात् वयं सर्वे स्वस्वकर्तव्ये नाम कार्ये, कर्तव्यम् इति शब्दस्य कृते पर्यायपदमस्ति कार्यं, वयं सर्वे स्वस्वकर्तव्ये नाम कार्ये तत्पराः भवामः। नाम अस्माकं यानि कार्याणि सन्ति तानि यदि वयं सम्यक् कुर्मः तर्हि राष्ट्रध्वजस्य सम्मानरक्षा भविष्यति। अन्ते तेजिन्दरः वदति, वयं सर्वे त्रिवर्णस्य ध्वजस्य जय जयकारं कुर्मः, भारतदेशस्य जय जयकारं कुर्मः। अतः सः वदति, जयतु त्रिवर्णः ध्वजः जयतु भारतं, जयतु त्रिवर्णः ध्वजः जयतु भारतम् इति सर्वे वदन्ति।